अथ अष्टमोऽध्यायः। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नमः. The Lord delivers Parikshit in the womb and is extolled by Kunti. Yudhishthira gives way to the grief. Suta uvacha atate samparetanam svanamudakamichyatam datum sa Krishna gangayam puraskritya ययुस्त्रियः तेनिनीयोदकं सर्वे विलप्य च भृशं पुनः आप्लुता हरिपादाब्ज राजपूतसरिज्जले तत्रासीनं कुरुपतिं धृतराष्ट्रं सहानुजं गान्धारीं पुत्रशोकार्तां पृतां कृष्णां च माधवः सान्त्वयामास मुनिभेर् हतबन्धूंश्चार्पितान् भूतेषु कालस्य गतिं दर्शयन्न प्रतिक्रियां साधयित्वा जातशत्रोः स्वयं राज्यं कितवैर्हृतं दातयित्वा सतो राज्ञा कचस्पर्शक्षतायुषः याजायित्वा श्वमेधैस्तं त्रिभिरुत्तमकल्पकैताद्यशपावनं दीक्षु शतमन्योरिवातनोत् आमन्त्र्य पाण्डुपुत्रांश्च शयनेयोधवसंयुतः द्वैपायनादिभिर्विप्रैः पूजितैः प्रतिपूजितः गन्तुं कृतमितर्ब्रह्मन् द्वारकां स्तमास्थितः उपलेभे विधावन्ती मुत्तरां भयविह्वलाम् उत्तर उवाच पाहि पाहि महायोगिन् देवदेव जगत्पते नान्यं त्वद्भयं पश्ये यत्र मृत्यु परस्परम् अभिद्रवति मामीश शरस्तप्ता यशो विभो कामं दहतु मां नाथ मामे गर्भो निपात्यतां सूत उवाच उपधार्य वचस्तस्य भगवान् भक्तवत्सलः अपाण्डवमिदं कर्तुं द्रोणेस्तत्रमबुध्यत तह्येवात मुनिश्रेष्ठ पाण्डवा पञ्चसायकान् आत्मनोऽभिमुखान् दीप्ता नालक्ष्यास्त्राण्युपादधुः व्यसनं वीक्ष्य तत्तेषाम् अनन्यविषयात्मनां सुदर्शनेन स्वास्त्रेण स्वानां रक्षां व्यधाद्विभुः अन्तस्तः सर्वभूतानाम् आत्मयोगेश्वरो हरिः स्वमायया वृणोद्गर्भ वैराट्याकुरुतन्तवे यद्यप्यस्त्रं ब्रह्मशिरस्त्वमोघं चाप्रतिक्रियं वैष्णवं तेज आसाद्य समशाम्यद्भृगु द्वः मामं स्थाह्येतदाश्चर्यं सर्वाश्चर्यमयेच्युते य इदं मायया देव्या सृजत्यवतिहन्त्यजः ब्रह्मतेजो विनिर्मुक्तैरात्मजैः सह कृष्णया प्रयाणाभिमुखं कृष्णम् இதமாக பிரதாசதி. ஓகே, இப்போ ஒருத்தர இவன் என்ன பண்ணுவான்னா, ஒருத்தர் இருக்கான் ரொம்ப கெட்டவன்.
दुर्योध्य उवाच नमस्ये पुरुषं त्वाद्यम् ईश्वरं प्रकृते परम् अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितं मायाजवनिकाचन्नम् अज्ञादोक्षजमव्ययं न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा तथा परमहंसानां मुनीनामलात्मनां भक्तियोगविधानार्थं कथं पश्येम हि स्त्रियः कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्ग्रये यथा हृषिकेशकेलन देवकी कंसेन रुद्धाति चिरं शुचार्पिता विमोचिताहं च सहात्मजा विभो त्वयैव नातेन मुहुर्विपद्घणात् विशान्महाग्ने पुरुषाददर्शन दशत्सभायावनवासकृच्छ्रुतः मृदे मृदेनेकमहारथास्त्रतो द्रौण्यस्त्र चास्म हरेभिरक्षितः विपदः सन्तु न शश्वत् तत्र जगद्गुरो भवतो दर्शनं यस्यात् पुनर्भवदर्शनं जन्मैश्वर्यश्रुतश्रीभिर्येदमानमदः पुमान् नैर्वाहत्यभिधातुं वै त्वामकिञ्चन गोचरं नमो किञ्चन वित्ताय निवृत्तगुणवृत्तये आत्मा रामाय शान्ताय कैवल्यपतये नमः मन्ये त्वां कालमीशानम् अनादिनिधनं विभुं समं चरन्तं सर्वत्र भूतानां यन्मितकली न वेद कश्चित् भगवन् चिकीर्षितं त्वमेह मानस्य नृणां विडम्बनं न यस्य कश्चिद् दयितोऽस्ति कर्ह चेत् द्वेषयश्च यस्मिन् विषमामते नृणां जन्म कर्म च विश्वात्मन् जस्यात् कर्तुरात्मनः तिर्यं नृषिषु याधसो तदत्यन्तविडम्बनम् गोप्या ददे त्वयि कृतागसि धाम तावत् याते दशाश्रुकलिलाञ्जन सम्भ्रमाक्षं वक्त्रं निनाय भयभावनय स्थितस्य सा मां विमोहयतिभिरपि यद्बिभेति केचिदाहुरजं जातं पुण्यश्लोकस्य कीर्तये यदो प्रियस्यान्ववाये मलयस्येव चन्दनम् अपरे वासुदेवस्य देवक्यां याचितोऽभ्यगात् अजस्त्वमस्य क्षेमाय वधाय च सुरद्विषाम् नायान्ये भुवो नाव इवो ददौ सीदन्त्या भूरिभारेण जातो ह्यात्मभुवार्तित भवेस्मिन् क्लिश्यमानानाम् अविद्या कामकर्मभिः श्रवणस्मरणार्थानि करिष्यन्निति केचन शृण्वन्ति गायन्ति गृह्णन्त्यभिक्ष
भिक्ष्णशः स्मरन्ति नन्दन्ति तवेहितं जना त एव पश्यन्त्यचिरेण तावकं भवप्रवाहोरपमं होपरं पदाम्बुजम् आप्यद्यनस्त्वं स्वकृते हितप्रभो जिहासि स्वित्सुहृदो नुजीविनः येषां न चान्यत् भवतः पदाम्बुजात् परायणं राजसुयोजितां हसां केवयं नामरूपाभ्यां यदुभे सह पाण्डवा भवतो दर्शनयर्हि ऋषिकाणामिवेशितुः नेयं शोभिष्यते तत्र यतेदानीं गदाधर त्वत्पदैरङ्किता भाति स्वलक्षणविलक्षितै इमे जनपदा स्वृद्धा सुपक्वौष दिविरुदः वनाद्रिर्नद्युदन्वन्तौ हेदन्ते तव वीक्षितै अत विश्वेश विश्वात्मान् विश्वमूर्ते स्वकेषु मे स्नेहपाशमिमं चिन्ते दृढं पाण्डुषु वृष्णिषु त्वयि मेनन्यविषया मतिर्मधुपते सकृत् रतिमुद्वहता दद्धा गङ्गेवौगमुदन्वती श्रीकृष्ण कृष्ण सख श्रीकृष्ण कृष्ण सख वृष्ण्य वृषभावनिदृग राजन्य वंशदहनान पवर्गवीर्य गोविन्द गोद्वेज सुरार्तिहार हरावतार योगेश्वर किल गुरो भगवन् नमस्ते श्रीकृष्ण कृष्ण सख वृष्ण्युर् शभाव निदृग राजन्यवंशदहनान पवर्गवीर्य गोविन्द गोद्विज सुरार्तिरावतार योगेश्वराखिल गुरो भगवन् नमस्ते Suta Uvacha. So 43rd Shlokam Bandhu is the end of Kunti Stuti. Suta Uvacha Prutayetam Kalpadai Parinuta Kilodayah Mandam Jahaza Vaikunto Mohayanniva Mayaya ताम्बाडमित्योपामन्त्र्य प्रविश्य गजसाह्वयं त्रियश्च स्वपुरं यास्यन् प्रेम्णा राज्ञा निवारितः व्यासाध्यैरीश्वरेहाज्ञै कृष्णेनाभूतकर्मणा प्रबोधितोऽपीति हासैनान् बोध्यत शुचार्पित आह राजा धर्मसुत चिन्तयन् सुहृदां वदं प्राकृतेनात्मना विप्रा स्नेहमोहवशं गतः अहो मे पश्यता ज्ञानं हृदि रूढं दुरात्मनः पारक्यस्यैव देहस्य बहव्यो मे क्षौहिणीर् हता बालद्विजसुहृन्मित्र पितरो भ्रातरो गुरुद्रोहः न मे स्यानिरयान्मोक्षो यपि वश्चायुधायुतै नैनो राज्ञा प्रजा भर्तुर्धर्मयुद्धे वदो द्विषाम् इति मे न तु बोधाय कल्पतो शासनं वचः श्रीनामद्दत्तबन्धूनां द्रोहो योऽसा विहोतित कर्मभिर्गृहमेदीये नाहं कल्पो व्यपोहितुं यथा पङ्केन पङ्काभः सुरया वा सुराकृतं भूतहृत्यां तथैवैकं न यज्ञैर्माष्टोर्महति श्रीमद्भागवते महापुराणे पारमहंसायां संहितायां प्रथमस्कन्धे कुन्तिस्तु